नमस्ताराय नमः नमः शंभवे च नमः ओम मयोभवे च नमः ओम नमः शंकराय च नमः ओम मयस्कराय च नमः ओम नमः शिवाय च नमः शिवधराय च नमः ओम नमः स्तेत्याय च नमः ओम कूल्याय च नमः ओम नमः पार्याय च नमः ओम अवार्याय च नमः ओम नमः प्रतरणाय च नमः ओम उत्तरणाय च नमः ओम नमः आधार्याय च नमः ओम आलात्याय च नमः ओम नमः शिष्प्याय च नमः ओम भेन्याय च नमः ओम भेमाय देवाय नमः ओम महते देवाय नमः ओम भवस्य देवसपत्ये नमः ओम सर्वस्य देवसपत्ये नमः ओम ईशानस्य देवसपत्ये नमः ओम मधुमते देवसपत्ये नमः ओम रुद्रस्य देवसपत्ये नमः ओम उग्रस्य देवसपत्ये नमः ओम भेमस्य देवसपत्ये नमः महतो देवस्य पत्ये नमः त्रिद्रन्द्रिणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वं समार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं समार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं समार्पणं निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वलाय नमः ॐ ज्वललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ एतः सोमस्य सूर्यस्य सर्वलिङ्गस्य स्थापयति पाणिमन्त्रं पवित्रं ब्रह्मराम्बा मल्लिकार्जुनस्वामिने नमो नमः नानाविधपरिमलपत्रपुष्पाणि पूजयामि ॐ ह्रीं नमः शिवाय बलाय नमः धूपमाग्रापयामि ॐ ह्रीं नमः शिवाय बलप्रमदनाय नमः दीपं दर्शयामि ॐ ह्रीं नमः शिवाय सर्वभूतदमनाय नमः काले नैवेद्यं दधाति ॐ भूर्भुवस्सवः तत्सवितुर्वरेण्यं ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं परिपादय अष्टाचक्रानवद्वारा देवानां पूरयोध्या तस्यागं हिरण्मयः कोशः स्वर्गो लोको ज्योतिषावृतः यो वेदाहं ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मेत् ब्रह्म च ब्रह्मा च आयक्येत्यं प्रजां ददुः सम्राजं जभराजं च विश्रेर्या च नो गृहे तस्मै राष्ट्रस्य या मुखे तया मासकं सृजामसि सन्ततश्रीरस्तु समस्तसमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु भ्रमराम्बा मल्लिकार्जुनस्वामिने नमो नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि नमस्करोमि मे गोपाय अमृतत्वाय जीवसे जातान्यनिष्यमानाञ्च अमृते सत्ये प्रतिष्ठितां చెప్పండి తాతయ్య గారు अभिप्रदग्रागहि श्रिया महापरिभातय सम्राजं जभराजं च विश्रेर्या च न गृहे लक्ष्मीराष्ट्रस्य यामके तया भासकं सृजामसि अग्निर्न देवस्य विजयत धात् सन्ततश्री समसमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु ब्रह्मराम्बा मल्लिकार्जुनस्वामिने नमो नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराज अघोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते सुरुद्ररूपेभ्यः
आनन्दकर्पूर्णीराजनं दर्शयामि नीराजनान्तरपुष्पार्घ्यं समर्पयामि नमस्करोमि नमस्करोमि हर नमः पार्वतीपतये हर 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 महादेव हर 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 नमः पार्वतीपतये हर हर महादेव हर ॐ धाता पुरस्ताद्यमुदाजहार तमेवं विद्वानमृतयः भवति सहस्रशीर्षं देवं विश्वाक्षं विश्वदम्भवम् विश्वदः परमान् नित्यं विश्वन्नारायणगं हरम् पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमत्यदम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरो ध्याताध्यानं नारायणः परः अन्तर्बहिर्जगतः सर्वं व्याप्य नारायणस्थितः पद्मकाशप्रदेकाशकं हृदयं जाप्यधोमुखम् ज्वालमालाकुलं भाति विश्वस्यायतनं महतो तस्यान्तरकं तस्मिन् सर्वं प्रतिष्ठितम् चक्रवकवञ्जुष्टन्नाहारमजरः कविः सन्तापयति स्पन्देहमापादतलमस्तकः लीलतो यदमध्यस्तात् विद्युल्लेखे वभास्वरा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः राजाधिराजाय प्रधय्य साहिरे समे कामान् कामकामाय मह्यम् कुबेराय वै श्रवणाय योपां पुष्पं वेद चन्द्रमा वा अपां पुष्पम् य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति योपामायतनं वेद वाजर्वा अपामायतनं यो वायोरायतनं वेद आपो वै वायोरायतनं य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति योपामायतनं वेद चन्द्रमा वा अपामायतनं यश्चन्द्रमदायतनं वेद आपो वै चन्द्रमदायतनं य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति योपामायतनं वेद पत्यञ्जो वा अपामायतनं यः पत्यञ्जस्यायतनं वेद आपो वै पत्यञ्जस्यायतनं य एवं वेद आयतनवान् भवति आयतनवान् भवति आयतनवान् भवति
आयतनवान् भवति योऽप्सुनामं प्रतिष्ठितां वेद चिन्तद्विष्णोर्बलमाहुः एको यद्धारयद्देवः पादाद्विष्णोर्बलमाहुः त्रिपदाद्धारयद्देवः आतनुष्व प्रतनुष्व आदित्ये चन्द्रवह्नानाम् इतस्यद्यगं सूर्यगतम् वारादञ्जनयात् ग्रेग्निम् पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तत्पुरुषाय विद्महे महादेवाय धीमहि तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तत्पुरुषाय विद्महे महासेनाय धीमहि तत्पुरुषाय विद्महे सुवर्णभक्षाय धीमहि वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि नारायणाय विद्महे वासुदेवाय धीमहि वज्रनखाय विद्महे तीक्ष्णदकृष्णाय धीमहि भास्कराय विद्महे महद्युतिकराय धीमहि वैश्वानराय विद्महे लालीलाय धीमहि कात्यायनाय विद्महे कन्याकुमारी धीमहि सहस्रपरमा देवी सदमूला सदाङ्कुरा काण्डात् प्ररोहन्ते परुषः परे यासतेन प्रतनोति सहस्रेण विरोहति अष्टक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा ॐ तद्ब्रह्मा ॐ तदात्मा ॐ तत्सर्वम् अन्तश्चरति बोधे जुगहायां विश्वमूर्तिषु वन्ददाभापोद्योतिरसमृतं ब्रह्म भूद्भुवस्सु भरो यज्ञो वे विष्णुः स्वत्र जहादे प्रतिष्ठायै स्वाहेति तन्नो विष्णुः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् यो वेदादो स्वरः प्रोक्तो वेदान्ते तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः सपरिवार समेत भ्रमराम्बा समेत मल्लिकार्जुन स्वामिने नमो नमः पादारविन्दयोः पुष्पाञ्जलिं समर्पयामि सुवर्णवेदोक्तमन्त्रपुष्पं समर्पयामि यानि कानि च पापानि जन्मान्त कृतानि च तानि तानि परिनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां याते वासरणागतवत्सल अन्यदा शरणं नास्ति त्वमेव सर्वम् तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कर्णाभ्यां प्रणामोश्च मनसा आत्मप्रदक्षिणसाष्टाङ्ग नमस्कारान् समर्पयामि क्षत्रं समर्पयामि चामरेर्विजयामि नृत्यं दर्शयामि गीतं श्रावयामि सहस्राचोपचार शक्त्योपचार भक्तोपचार पूजान् समर्पयामि हिरण्यपात्रमतो पूर्णं दधाति అలాగే
అయిపోయింది, ఇది అయిపోయింది. హలో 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 బ్రహ్మరాంబ మల్లికార్జున స్వామి దేవతార్పణమస్తు. అందరూ కూడా చెప్పండి. అపరాధ సహస్రాని క్రియంతే అహర్నిశం మయ దాసోహం ఇతి మాం మత్వ క్షమస్వ. పరమేశ్వర ఆయుర్దేహి యశోదేహి శ్రియం సౌఖ్యం చ దేహి మే పుత్రాన్ పౌత్రాన్ ప్రపౌత్రాంశ్చ దేహి మే పరమేశ్వర. స్వస్తి గురుగారు అనండి. స్వస్తి